वासुदेवाय। श्रीमद्भागवत महापुराणं द्वितीयः स्कन्धः अथ प्रथमोऽध्यायः। श्रीशुक उवाच। वरीयाने स्थिते प्रश्नः क्रतो लोकहितं नृप। आत्मवित्संमितः पुंसां श्रोतव्यादिषु यः परः। श्रोतव्यादीनि राजेन्द्र नृणां सन्ति सहस्रशः। अपश्यतामात्मतत्त्वं ग्रहेषु ग्रहमेधिनां। निद्रया ह्रियते नक्तं व्यवायेन च वावयः। दिवाचार्थे हया राजन् कुटुम्ब भरिणेन वा। देहापत्तिकलत्रादिस्त्वात्मसैन्ये स्वसत्स्वपि। तेषां प्रमत्तो निधनं पश्यन्नपि न पश्यति। तस्माद् भारत सर्वात्मा भगवानीश्वरो हरिः। श्रोतव्यः कीर्तितव्यश्च स्मर्तव्यश्चेच्छता वयम्। एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया। जन्मलाभः परः पुंसा मन्ते नारायण स्मृतिः। प्रायेण मुनयो राजन् निवृत्ता विधिसेधतः। नैर्गुण्यस्थरमन्ते स्म गुणानुकथने हरेः। इदं भागवतं नाम पुराणं ब्रह्मसंहितम्। अधीतवान् द्वापरादौ पितुर्द्वैपायनादहम्। परिनिष्ठितोऽपि नैर्गुण्ये उत्तमश्लोके लीलया। गृहीतचेता राजर्षे आख्यानं यदधीतवान्। तदहं तेभिः दास्यामि महापौरुषिको भवान्। यस्य श्रद्धदतामासु स्यान्मुकुन्दे मतिः सति। एतन्निर्विद्यमानानामिच्छतामकुतो भयम्। योगिनां नृपि निर्णीतं हरिनामानुकीर्तनम्। किं प्रमत्तस्य बहुभिः परोक्षैर्हायेनैरिह। वरं मुहूर्तं विदितं घटित श्रेयसे यतः। खट्वाङ्गो नाम राजर्षिर्ज्ञात्वे यत्तां विहायुषः। मुहूर्तात् सर्वमुत्सृज्य गत्वा न भयं हरिं। तवाप्येतर्हि कौरव्य सप्ताहं जीवितावधि। उपकल्पय तत्सर्वं तावद्यत्साम्परायिकम्। अन्त्यकाले तु पुरुष आगते गतसाध्वसः। छिन्द्यादसङ्गशस्त्रेण स्पृहां देहेनु ये च तं। गृहात् प्रव्रजितो धीरः पुण्यतीर्थजलाप्लुतः। शुचौ विविक्त आसीनो विधिवत् कल्पितासने। अभ्यसीन् मनसा शुद्धं त्रिव्रत ब्रह्माक्षरं परं। मनो यच्चितश्वासो ब्रह्म बीजमविस्मरन्। नियच्छेत् विषयव्योक्षान् मनसा बुद्धि सारथिः। मनः कर्मभिराक्षिप्तं शुभार्थे धारयेत् धिया। तत्रैकावयवं ध्यायेदभ्युच्छिन्नेन चेतसा। मनो निर्विषयं युक्त्वा ततः किञ्चन न स्मरेत्। पदं तत्परमं विष्णोर्मनो यत्र प्रसीदति। रजस्तमोभ्यामाक्षिप्तं विमूढं मन आत्मनः। यच्छेद्धारिणया धीरो हन्ति या तत्कृतं मलं। यस्यां सन्धार्यमाणायां योगिनो भक्तिलक्षणः। आसु सम्पद्यते योग आश्रयं भद्रमीक्षतः। राजोवाच। यथा सन्धार्यते ब्रह्मन् धारणा यत्र सम्मता। यादृशी हरे दासु पुरुषस्य मनोमलम्। श्रीशुक उवाच। जितासनो जितश्वासो जितसङ्गो जितेन्द्रियः। स्थूले भगवतो रूपे मनः सन्धारयेत् धिया। विशेषस्तस्य देहोऽयं स्थविष्टश्च स्थवीयसाम्। यत्रेदं दृश्यते विश्वं भूतं भव्यं भवच्च सत्। आण्डिकोऽस्ति शरीरेऽस्मिन् सप्तावरणसंयुते। वैराजः पुरुषो योऽसौ भगवान् धारिणाश्रयः। पातालमितस्य हि पादमूलं
पठन्ति पाष्टिप्रपदे रसातलं महातलं विश्वसृजोऽथ गुल्फौ तलातलं वै पुरुषस्य जङ्घे द्वे जानुनी सुतिलं विश्वमूर्ते रुरुद्वयं वितलं चातलं च महीतलं तज्जघनं महीपते नभस्थलं नाभिसरो गृह्णन्ति उरस्थलं ज्योतिरनीकमस्य ग्रीवामहर्वदनं वै जनोस्य तपोरराटिं विदुरादिपुंसः सत्यं तु शीर्षाणि सहस्रशीर्षः इन्द्रादयो बाहव आहुरुस्त्राः कर्णौ दिशा श्रोत्रममस्य शब्दः नासत्यदस्त्रौ परमस्य नासे घ्राणुस्य गन्धो मुखमग्निरिद्धः द्यौरक्षिणी चक्षुरभूत्पतङ्गः पक्ष्माणि विश्वोरहिणी उभे च तद्भ्रूविजृम्भः परमेष्ठिदृष्ट्या मापोस्य तालुरस एव जिह्वा छन्दास्यनन्तस्य शिरो गृह्णन्ति द्रष्टायमस्नेहकला द्विजानि हासो जनोन्मादकरी च माया दुरन्त सर्गो यदपाङ्गमोक्षः व्रीडोत्तरोष्ठोधर एव लोभो धर्मास्तु नो धर्मपथोऽस्य पृष्ठम् कस्तस्य मेढ्रं रसणौ च मित्रौ कुक्षे समुद्रा गिर्योऽस्ति सङ्घाः नद्योऽस्य नाड्योऽथ तनुरुहाणि महीरुहा विश्वतनोर्नपेन्द्र अनन्तवीर्यः श्वसितं मातरिस्वा गतिर्वयः कर्मगुणप्रवाहः ईशस्य केशान् विदुरम्बुवाहन् वासस्तु सन्ध्यां कुरुवर्य भूम्नः अव्यक्तमाहुर्हृदयं मनश्च स चन्द्रमाः सर्वविकारकोशः विज्ञानशक्तिं महिमा मनन्ति सर्वात्मनोऽन्तःकरणं गिरित्रम् अश्वासुतर्युष्टृगजानखानि सर्वे मृगाः पशवः श्रोणिदेशे वयांसि तद्व्याकरणं विचित्रम् मनुर्मनीषा मनुजो निवासः गन्धर्वविद्याधरचारिणाप्सरः स्वरस्मृतिरसुरानीकवीर्यः ब्रह्माननं छत्रभुजो महात्मा विडूरुरङ्घ्रिश्रितकृष्णवर्णः नानाभिधाभिज्यगणोपपन्नो द्रव्यात्मकः कर्मवितानि योगः यानि सावीश्वरविग्रहस्य यः सन्निवेशः कथितो मया ते सन्धार्यतेऽस्मिन् वपुषे स्थविष्ठे मनः स्वबुद्ध्या नयतोऽस्ति किञ्चित् स सर्वधीवृत्यनुभूति सर्व आत्मा यथा स्वप्नजनेक्षितैकः तं सत्यमानन्दनिधिं भजेत नान्यत्र सज्जेत यत् आत्मपातः। जय जय श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वितीयस्कन्धे महापुरुषसंस्थानवर्णने प्रथमोऽध्यायः। श्रीकृष्णार्पणमस्तु।